तस्माद्रजो रागविषादमन्यो मानस्पृहा भयदैन्यादिमूलम् हित्वा गृहम् संसृतिचक्रवालम् नृसिंहपादम् भजता कुतो भयम्। हरिवर्षे खण्डे भगवान् नरहरिरूपेण आस्ते। तद्दयितम् रूपम् महापुरुषगुणभाजनः महाभागवतः दैत्यदानव कुलतीर्थीकरण शीलचरितः प्रह्लादः अव्यवधान अनन्यभक्तियोगेन सह तद्वर्षपुरुषैः उपास्ते। इदं च उदाहरति। हरिवर्षखण्डे महाभागवतः प्रह्लादः भगवन्तं नृसिंहम् एवम् उपास्ते इति भागवते श्रूयते। अयं तु संसारः इदं च गृहम् अनेकदोषाणां मूलम् अनुभूयते। अत्र रजोगुणेन आविष्टः जीवः दृश्यते। अनेके रागाः अपेक्षाः सर्वान् अस्मान् बाधन्ते। कदाचन विषादः, कदाचन मन्युः क्रोधः, कदाचन मानः दुरभिमानः स्वाभिमानो वा, कदाचित् स्पृहा दुराशा। सर्वदा च भयग्रस्तः अयं संसारः इदं गृहम्। दैन्यमपि सर्वदा अस्मिन् जीवने वर्तते एव। औपस्थ्य जैह्य कार्पण्यात् गृहपालायते जनः इति भागवतमेव अन्यस्मिन् प्रकरणे भणति। सर्वेपि जीवाः अस्मत्सदृशाः उपस्थस्य इन्द्रियस्य कारणेन जिह्वेन्द्रियस्य कारणेन च अन्येषां स्थानमानधनवताम् अधीनः भूत्वा दैन्यम् अनुभवति। सर्वोऽपि संसारी भवितुमिच्छति, गृही भवितुमिच्छति। सांसारिकं सुखं च अनुभवितुमभीप्सते। तेन च कारणेन धनमपि सम्पादयितुं प्रयतते। धनस्य सम्पादनार्थम् अनेकानि कार्याणि यदा कर्तुं सः उद्यतते तदा अन्येषां बलिनाम् अधीनः भवति। इदमेव उपस्थस्य इन्द्रियस्य कारणेन दैन्यं भवति इत्युक्तम्। जिह्वेन्द्रियस्य कारणेन च सर्वेषाम् अस्माकम् उदरं तु पूरणीयमेव अस्मिन् संसारे। एवं च उदरपूरणार्थं भोजन अन्न सम्पादनार्थं दैन्यम् अनुभवति सर्वोऽपि पुरुषः, सर्वापि स्त्री। भयमपि अस्मिन् संसारे भवत्येव। अन्येभ्यः बलिभ्यः दुष्टेभ्यश्च अस्माकं भयं भवति। कदाचित् सम्पादितं धनं नष्टं भवेदिति भयं भवति। अनेकाः स्पृहाः दुराशाः अस्मान् ग्रसन्ति। ताश्च दुराशाः पूरयितुं न प्रभवति अयं जीवः। तेन पुनः पुनः भयमेनं बाधते। तीव्रेण स्वाभिमानेन तीव्रतरेण दुरभिमानेन
तीव्रतमेन सन्मानसम्पादना प्रयत्न विशेषेण अस्य दुःखं भवति। सर्वोऽपि अस्मिन् लोके स्वाभिमानी जीवितुम् इच्छति, सन्मानं च परेभ्यः प्राप्तुम् इच्छति, अपमानं च निवारयितुम् इच्छति। एतेषु कार्येषु यदा सः कांश्चन प्रयत्नविशेषान् विधत्ते तदा नूनमस्य दुःखं भवत्येव। यदा अस्माकं रागाः स्पृहाश्च पूरयितुं न शक्यन्ते तदा एनं मन्युः कोपः आविशति, विषादश्च भवति। अतः सर्वेपि जीवाः इदं गृहम् इमं संसारं त्यजेयुः। अपि च अकुतो भयं नृसिंहपादं भजेयुः। नरसिंहस्य पादयोः, नरसिंहस्य स्वरूपे च न किमपि भयं स्वतः वर्तते। सः स्वयं निर्भयः पुरुषः। कोऽपि जीवः अस्मिन् संसारे अस्मिन् प्रपञ्चे तं सर्वोत्तमं परमात्मानं नरसिंहं भीषयितुं समर्थः। स एव सर्वान् अस्मान् भीषयति, वायुं भीषयति, एवं च वायुः पवते। अस्यैव च नरसिंहस्य भयेन ग्रस्तः सूर्यः उदेति। अस्मात् नृसिंहदत्तात् भयादेव अग्निश्च इन्द्रश्च कार्यं कुर्वतः। पञ्चमः मृत्युरपि अस्मादेव नरहरेः भीतः धावति संसारे स्वस्य कार्याणि कुर्वन् इति वदति तैत्तिरीयोपनिषत्। एवं च स्वयं भयरहितोऽयं नृसिंहः। अपि च खलः इति भागवते एव सः प्रास्तूयत। स्वस्यस्तु विश्वस्य खलः प्रसीदताम् खलोऽयम्। अयं यद्यपि नृसिंहः खलनायकः, तदर्थस्तु संहारकर्ता नृसिंहः प्रसीदताम्। सर्वेषाम् अस्माकं विषये प्रसन्नो भूयात्। ध्यायन्तु भद्राणि शिवं मनोधिया। सर्वेषाम् अस्माकं शुभं भूयात्। मनश्च भद्रं भजता अधोक्षजे। अधोक्षजे भद्रं मनः भवतु सर्वेषाम् अस्माकम्। एवं च स्वयं भयरहितोऽयं नरहरिः भक्तानां भयमपि परिहरति। यद्यपि संसाररूपं भयं स एव ददौ, स एव च तं भयं परिहरिष्यति। भयकृत् भयनाशनः इति विष्णुसहस्रनाम स्तोत्रे सः एवं स्तूयते। अतः तस्य पादं, तस्य स्वरूपमेव सर्वैरस्माभिः संसारभयग्रस्तैः भज्येत। अस्य श्लोकस्य अन्योप्यर्थः मम एवं प्रतिभाति। संसारे वर्तमानानाम् अस्माकं दैन्यं भवति परेभ्यः, परेभ्यः एव दैन्यं भवति, परेभ्यः भयं, परेभ्यः विषादः भवति, क्रोधोऽपि भवति। एवम् अनेकैः दोषैः वयमेव बाध्यमानाः वर्तामहे। परन्तु कदाचित्
अस्माभिरेव परां प्रति दैन्यं दत्तं, भयं दत्तं, मन्युः कोपः प्रकाशितः, विषादश्च भवति अस्माभिः अन्येषां। सर्वेषाम् अस्माकम् अयं स्वभावः यत् या काचित् बाधा अन्येभ्यः बलिभ्यः दुर्बलेभ्यो वा स्थानमानधनापन्नेभ्यः अस्मान् प्रति भवति इति सर्वे वयं चिन्तयामः। परन्तु अस्माभिः अपि अन्यान् प्रति यत् भयं क्रियते, यद् अपमाननं दीयते, अस्माभिरपि परेभ्यः कुप्यते, विषादः तीव्रमपि दुःखं दीयते परां प्रति अस्माभिरेव। एते अस्माकं दोषास्तु नैव अस्माभिः परिगण्यन्ते, परेषामेव दोषाः परिगण्यन्ते। यथा महाभारते उच्यते, सेन्द्रान् गर्हयते देवान् आत्मानं न कथञ्चन। अयं तु मनुष्यः इन्द्रादिदेवानेव गर्हते, निन्दयते, तेषामेव दोषान् प्रकाशयते, आत्मानं स्वस्य दोषांस्तु नैव सः जानाति, तांश्च दोषान् परिहर्तुं नैव च प्रयतते। अयमेव खलु संसारस्य स्वभावः, इदमेव खलु गृहजीवनस्य कष्टम्। अतः भयकृतः भयनाशनस्य अकुतो भयस्य नरसिंहस्य पादावेव अनन्यया भक्त्या संभज्य तमेव परमात्मानं प्राप्तुं यतेमहि इति नृसिंहपादार्पणमस्तु।